अथ षट्चत्वारिंशः सर्गः। ततोऽद्यां पृथिवीं चैव वीक्षमाणा मनूकसः ददिशुः सन्ततौ बाणैर्भ्रातरौ रामलक्ष्मणौ। दृष्ट्वेवोपरते देवे कृतकर्मणि राक्षसे आजगामाथ तं देशम् ससुग्रीवो विभीषणः। नीलश्च द्विविदो मैन्द शुषेणः कुमुदोऽङ्गद तूर्णम् हनुमता सार्ध मन्वशोचन्त राघवौ। अचेष्टौ मन्दनिःश्वासौ शोणितेन परिप्लुतौ शरजालाचितौ स्तब्धौ शयानौ शरतल्पगौ। निःश्वसन्तौ यथा सर्पौ निश्चेष्टौ मन्दविक्रमौ रुधिरश्रावदिग्धाङ्गौ तपनीयाविवध्वजौ। तौ वीरशयने वीरौ शयानौ मन्दचेष्टितौ यूथपैः स्वैः परिवृतौ बाष्पव्याकुललोचनैः। राघवौ पतितौ दृष्ट्वा शरजालसमन्वितौ बभूवुर्व्यथिताः सर्वे वानराः सविभीषणाः। अन्तरिक्षम् निरीक्षन्तो दिशः सर्वाश्च वानराः न चैनम् माययाच्छन्नम् ददृशो रावणिम् रणे। तम् तु माया प्रतिच्छन्न माययैव विभीषणः वीक्षमाणो ददर्शाग्रे भ्रातुः पुत्रमवस्थितम्। तमप्रतिमकर्माणमप्रतिद्वन्द्वमाहवे ददर्शान्तर्हितम् वीरम् वरदानाद्विभीषणः तेजसा यशसा चैव विक्रमेण च संयुतः। इन्द्रजित्वात्मनः कर्म तौ शयानौ समीक्ष्य च उवाच परमप्रीतो हर्षयन् सर्वराक्षसान्। दूषणस्य च हन्तारौ खरस्य च महाबलौ साधितौ मामकैर्बाणैर्भ्रातरौ रामलक्ष्मणौ। नेमौ मोक्षयितुम् शक्या वेतस्मादिषु बन्धनात् सर्वैरपि समागम्य सर्षिसङ्घैः सुरासुरैः। यत्कृते चिन्तयानस्य शोकार्तस्य पितुर्मम अस्पृष्ट्वा शयनम् गात्रैस्त्रिया मायाति शर्वरी। कृत्स्नेयम् यत्कृते लङ्का नदी वर्षाश्विवाकुला सोऽयम् मूलहरोऽनर्थः सर्वेषाम् शमितो मया। रामस्य लक्ष्मणस्यैव सर्वेषाम् च भनौघसाम् विक्रमा निष्फलाः सर्वे यथा शरदितो यदाः। एवमुक्त्वा तु तान् सर्वान् राक्षसान् परिपश्यतः यूथपानपि तान् सर्वांस्ताडयत् स च रावणिः। नीलम् नभविराहत्य मैन्दम् सद्विविदम् तथा स्त्रिभिस्त्रिभिरमित्रघ्नस्ततापः परमेषुभिः। जाम्बवन्तम् महेश्वासो विद्ध्वा बाणेन बक्षसि हनुमतो वेगवतो विससर्जशरान्दश। गवाक्षम् शरभम् चैव ताभप्यमितविक्रमौ द्वाभ्याम् द्वाभ्याम् महावेगो बिव्याध युधिरावणिः। गोलाङ्गूलेश्वरम् चैव बालिपुत्रमथाङ्गदम् बिव्याध बहुविर्बाणैस्त्वरमाणोऽथ रावणिः। तान् वानरवरान् भित्त्वा
शरैरग्निशिखोपमैः ननादबलवांस्तत्र महासत्त्वः स रावणिः। तानर्दयित्वा बाणौघैः स्त्रासयित्वा च बानरान् प्रजहास महाबाहुर्वचनं चेदमब्रवीत्। शरबन्धेन घोरेण मया बद्धौ च मुमुखे संहितौ सहितौ भ्रातरावेतौ निशामयत राक्षसाः। एवमुक्तास्तु ते सर्वे राक्षसाः कूटयोधिनः परं विस्मयमापन्नाः कर्मणा तेन हर्षिता। परं विस्मयमापन्नाः कर्मणा तेन हर्षिताः। विनेदुश्च महानादान् सर्वे ते जलदोपमाः हतो राम इति ज्ञात्वा रावणिं समपूजयन्। निष्पन्दौ तु तदा दृष्ट्वा भ्रातरौ रामलक्ष्मणौ वसुधायां निरुच्छ्वासौ हतावित्यन्वमन्यत। हर्षेण तु समाविष्ट इन्द्रजित्समितिञ्जयः प्रविवेश पुरीं लङ्काम् हर्षयन् सर्वनैरृतान्। रामलक्ष्मणयोर्दृष्ट्वा शरीरे सायकैश्चिते सर्वाणि चाङ्गोपाङ्गानि सुग्रीवं भयमाविशतु। तमुवाच परित्रस्तं वानरेन्द्रं विभीषणः सबाष्पवदनं दीनं शोकव्याकुललोचनम्। अलं त्रासेन सुग्रीव बाष्पवेगो निगृह्यताम् एवं प्रायाणि युद्धानि विजयो नास्ति नैष्ठिकः। सभाग्यशेषतास्माकं यदि वीर भविष्यति मोहमेतौ प्रहास्येते महात्मानौ महाबलौ। पर्यवस्थापयात्मान मनाथं मां च वानर सत्यधर्माभिरक्तानां नास्ति मृत्युकृतं भयम्। एवमुक्त्वा ततस्तस्य जलक्लिन्नेन पाणिना सुग्रीवस्य शुभे नेत्रे प्रममार्जबिभीषणः। ततः सलिलमादाय विद्यया परिजप्य च सुग्रीवनेत्रे धर्मात्मा प्रममार्जबिभीषणः। विमृज्य वदनं तस्य कपिराजस्य धीमतः अब्रवीत्कालसम्प्राप्त मसम्भ्रान्तमिदं वचः। न कालः कपिराजेन्द्र वैक्लव्यमविलम्बितुम् अतिस्नेहोऽपि कालेऽस्मिन् मरणायोपकल्पते। तस्मादुत्सृज्य वैक्लव्यम् सर्वकार्याविनाशनम् तस्मादुत्सृज्य वैक्लव्यम् सर्वकार्यविनाशनम् हितं रामपुरोगाणां सैन्यानामनुचिन्तय। अथवा रक्षतां रामो यावत्संज्ञाविपर्ययः लब्धसंज्ञौ हि काकुत्स्थौ भयं नौ व्यपनेष्यतः। नैतत्किञ्चन रामस्य न च रामो मुमूर्षति नैहेनं हास्यते लक्ष्मीर्दुर्लभाया गतायुषाम्। तस्मादाश्वासयात्मानं बलं चाश्वासयस्वकं यावत्सैन्यानि सर्वाणि पुनः संस्थापयाम्यहम्। एते हि फुल्लनयना स्त्रासादागतसाध्वसाः कर्णे कर्णे प्रकथिता हरयो हरिसत्तमा। मां तु दृष्ट्वा प्रधावन्त मनीकं सम्प्रहर्षितं त्यजन्तु हरयस्त्रासं
भुक्तपूर्वामिव श्रजम् समाश्वास्य तु सुग्रीवं राक्षसेन्द्रो विभीषणः विद्रुतं वानरानीकं तत्समाश्वासयत् पुनः इन्द्रजित्तु महामायः सर्वसैन्यसमावृतः विवेशनगरीं लङ्कां पितरं चाभ्युपागमत् तत्र रावणमासाद्य अभिवाद्य कृताञ्जलिः आचचक्षे प्रियं पित्रे निहतौ रामलक्ष्मणौ उत्पपात ततो हृष्टः पुत्रं चापरिषस्वजे रावणो रक्षसां मध्ये श्रुत्वा शत्रूनिपातितौ उपाघ्राय च तं मूर्ध्नि पप्रच्छ प्रीतमानसः पृच्छते च यथा वृत्तं पित्रे तस्मै न्यवेदयत् यथा तौ शरबन्धेन निश्चेष्टौ निष्प्रभौ कृतौ सहर्षवेगानुगतान्तरात्मा श्रुत्वा गिरं तस्य महारथस्य जहौ ज्वरं दाशरथेः समुत्थं प्रहृष्टवाचाभिननन्दपुत्रम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे षट्चत्वारिंशः सर्गः।